ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। धातूनां तुमनन्त रूपाणि अद्य मकारादि धातूनां रूपाणि पश्यामः। गतवर्गे पवर्गे पकारादि पर्यन्तं दृष्टवन्तः। अद्य मकारादि धातोः तुमन्तरूपम्। मण्ड धातुः औपदेशिकरूपमस्ति मडि इदित्वात् इकारः इत् वर्णः तेन धातोः किं भवति? यस्य धातुः इदितः भवति तस्य किं भवति? नुम् आगमः। नुम् आगमः भवति। तेन नुम् आगमं कृत्वा नकारः नकारस्य अनुस्वारादेशः अनन्तरं परः सवर्णः तत्तु नकारः। अतः मण्ड इति धातुः सेट् धातुः एव। तेन मण्डितुम् मण्डितुम् इति रूपम्। चुरादिगणे अपि मडि मण्ड धातुः वर्तते। तत्र किं रूपम्? मण्डयितुम्। मण्डयितुम्। मण्डी मण्डे मण्डय मण्डयितुम् चुरादिगण धातोः रूपम् मण्डयितुम्। मद् मद् धातुः मदी इति धातुः मद् धातुः भुवादिगण धातुः सेट् धातुः। भुवादिगणे अपि वर्तते दिवादिगणे अपि अस्ति। तत्रापि सेट् एव। तेन रूपं मदितुम्। मदितुम् मन् धातुः दिवादिगण मन् धातुः मन्यते मन्येते मन्यन्ते इति रूपम्। मन्तुम् मन्तुम् अनिट् एव। मन्तुम् चिन्तयितुम् इत्यर्थः। मन्त्र धातुः कुत्र वर्तते? चुरादिगणे। मन्त्रयितुम्। चुरादिगणे धातोः औपदेशिकरूपं मन्त्री।
तेन नुम् आगमं कृत्वा मन्त्र इति रूपं मन्त्री मन्त्रयितुम् मन्त्रयितुम् इत्युक्ते गुप्तपरिभाषणं डिस्कसिंग privately मन्त्रयितुम् अतः मन्त्रः एव मन्त्र is something should not be chanted loudly. Then मन्त्र मन्त् मति इति धातुः एतदपि चुरादिगणे द्वादिगणे वर्तते क्षम्यतां द्वादिगणे इदित् मथित् धातुः द्वादिगणे वर्तते न तु चुरादिगणे द्वादिगणे मत् तस्य मन्त् सेट् मन्तितुम् भवतु अनन्तरं मस्ज् धातुः अस्ति मस्ज् कुत्रापि अस्माभिः दृष्टं कुत्र वाभ्रश्च राज मृज यश्च क्षम्यतां तत्र नास्ति कुत्र अस्ति तत्र मस्ज् धातुः तत्र नास्ति भ्रष्ट धातुः अस्ति भ्रष्ट धातुवत् भवति किन्तु मस्ज् तत्र नास्ति मस्ज् धातोः नुम् मस्ज् तथा नश् धातोः पूर्वं दृष्टं नुम् भवति इति तत्र मस्जि दशोर्जलि मस्ज् धातुः नश् धातोः जलादिप्रत्यये परे नुम् भवति इति पूर्वं दृष्टम् अतः मस्ज् प्लस तुमुन् तत्र किं भवति सकारस्य तत्र तत्र अत्र कुत्र भवति नुम् आगमः अस्य धातोः विशेषणम् अस्ति यत् मस् धातोः जलादिप्रत्यये परे नुम् आगमः भवति तदेव विशेषणम् अत्र तुम् इति जलादिप्रत्ययः इत्युक्ते धातुः अनिट् धातुः कुत्र नुम् भवति मित् नुम् इति मित् आगमः मित्वात् अचः परः एव अत्र एव भवितव्यं किन्तु अत्र न भवति कुत्र भवति तत्र विशेष तत्र अन्यं विशेषं वार्तिकम् अस्ति तत्र तकारः जकारः अस्ति किल अत्र एकं वार्तिकम् अस्ति मस्जेः अन्त्यात् पूर्वं नुम् वाच्यः नुम् आगमः धातोः जकारात् पूर्वं भवति अत्र नुम् भवति यद्यपि सामान्य नियमः अस्ति अचः परः किन्तु अत्र वार्तिकम् अस्ति विशेषवार्तिकम् एतदर्थं मस्जेः अन्त्यात् पूर्वः अन्त्यवर्णः कः जकारात् पूर्वं नुम् भवति तेन किं भवति अनन्तरं तेन सकारस्य लोपः कथं भवति संयोगवर्णात् परः जल् वर्णे परे अथवा पदान्ते तर्हि आदिवर्णस्य सकारस्य लोपः तेन लोपं कृत्वा मञ्च् अपदान्त नकारस्य नुम् अनन्तरं परसवर्णः तेन तत्पूर्वं किं भवति जकारः चकारः च वर्गः जलि परे जकारादेशः तत्कृत्वा अनन्तरं मकारस्य अनुस्वारस्य परसवर्णः अन्ते चर्तुमपि भवति तेन ककारः
यदा रूपं मङ्क्तुम् इति रूपं भवति. Okay, I will write in detail, or I will explain. This is special one. This dhatu as well as nash dhatu. Nash dhatu is simple, but this must plus tum, please see. Jaladi pratyaya pare num bhavati. Second step. Okay. Otherwise, चिन्तयामि निष्ठा प्रक्रियायाम् अस्माभिः दृष्टं तान्तरूपं तत्र एव दृष्टमिति. मस् धातोः रूपं मस्य प्लस् तुम्. मस् धातोः विशेषनियमः अस्ति. किमस्ति? मस् धातोः नुम् आगमः भवति. कुत्र भवति? अत्र न भवति, किन्तु चकारस्य अन्त्यात् पूर्वं. कथं भवति? कथं नुम् भवति? अत्र विशेषसूत्रमस्ति. मस् धातुः तथा नश् धातुः. मस्जेः संस्कृते लिखामि, न तु सूत्रं, सूत्रार्थं लिखामि. मस् धातोः जलादि. जलादि इत्युक्ते किं? प्रत्यये. जलादि प्रत्यये परे नुम् भवति इति नियमः अस्ति. नुम् भवति. मस् धातोः जलादि प्रत्यये नुम् भवति. तत्रापि नुम् कुत्र भवति? तत्रापि नुम् कुत्र भवति इति सामान्यतः कुत्र भवति? अचः अन्त्यात् अचः. अन्त्य अच् वर्णात् परः. अन्त्यात् अचः परः भवति. सामान्येन नुम् परः भवति. परः नुम् भवति. किन्तु अत्र अस्मिन् विषये एकं विशेषवार्तिकमस्ति. तेन किं तद्वार्तिकम् इति पृच्छेत्, मस्जेः अन्त्यात् पूर्वः नुम् वाच्यः इति वार्तिकेन अन्त्यवर्णः कः? जकारः. वार्तिकेन अन्त्य जकारात् पूर्वं जकारात् पूर्वः नुम् भवति. नुम् आगमः भवति. जकारात् पूर्वं पूर्वः भवति. नुम् भवति. एतत् केन सूत्रेण? मस्जि शोर् जलि इति सूत्रमस्ति. सूत्रसंज्ञा द्रष्टव्यं भवतु. एतदेव वार्तिकम्. मस्जेः अन्त्यात् पूर्व वाच्यः इति वार्तिकम्. अवगम्यते. तेन नुम् कुत्र भवति? जकारात् अन्त्यवर्णात् जकारात् पूर्वं भवति. कृत्वा रूपम् इदानीं मङ्क्तुम् भवतु. कथं मङ्क्तुम् इति रूपम्? यत् सूत्रं 7130. अनन्तरं नुम् कृत्वा अत्र संयोगः अस्ति. नकारः
तत्परः संयोगवर्णः जकारः जल वर्णः। संयोगान्तस्य पदस्य अथवा क्षम्यतां स्कोः संयोगाद्योः यत्र संयोगवर्णः अस्ति तत्र आदिस्थसकारः च लोपः भवति जली परे जलवर्णे परे अथवा पदान्ते इति सूत्रेण अत्र संयोगः अस्ति तत्परः जल वर्णः अस्ति अतः सकारस्य लोपः भवति। संयोग जली परे संयोग संयोगस्य आदि सकारस्य लोपः भवति। आदिष्ट सकारस्य लोपः लोपं कृत्वा तत्र अनन्तरं किं कर्तव्यं धातुः चवर्गान्त धातुः जलि परे कुत्वं भवति। कुत्वं कृत्वा ककारादेशः अनन्तरं पदान्तकारस्य जलि परे नुम् भवति। तेन नुम् क्षम्यताम् अनुस्वारादेशः अनुस्वारादेशः अनुस्वारस्य यदा यै वर्णः परः अस्ति तत्र परसवर्णः अपि भवति। परसवर्णः अनन्तरं चर्त्वं तेन वर्णस्य गकारस्य स्थाने चर् आदेशः चर्त्वं कृत्वा अन्ते रूपं सिद्ध्यति मन्तुम् इति रूपम्। मन्तुम् इति रूपम् एतत् स्मर्तव्यम्। पश्यतु एकवारं पुनः। मस्ट् प्लस् तुम् नुम् आगमः कुत्र भवति? अतो अचः अन्त्यात् अचः परः किन्तु अन्त्य वर्णात् पूर्वम् इत्युक्ते सकार जकारयोः मध्ये कृत्वा अनन्तरम् आदिष्टचकारस्य संयोगस्य आदिष्टचकारस्य लोपं कृत्वा चर्त्वं भवति। चर्त्वं कृत्वा अनन्तरम् अपदान्तनकारस्य जलि परे किं भवति? अनुस्वारादेशः अनुस्वारस्य परसवर्णादेशः अन्ते चर्त्वं कृत्वा मन्तुम् इति रूपम्। अवगम्यते? अंडरस्टैंड? यस Yes, Guruji. Yes, sir. Yes, Guruji. all these details cannot be written, they're not possible, so remember. So विशेष नियमः अस्ति, that I write just विशेष नियमेन रूपसिद्धिः। What niyama? You have to refer this document. I will send this up later. Okay. Then must dhatoho rupam ma dhatuhu. Mane to measure. Matum anit rupam anit dhatuhu. Man dhatu. Churadigana dhatuhu. Man puchayam manayitum. Then marga तदपि चुरादिगण धातुः एव मार्गयितुम्। मिल धातुः मिलति मिलतः मिलन्ति इति रूपम्।
तुदादिगणधातुः तस्य मिलित मिलितुम् मील् इति धातुः अस्ति चुरादिगणे तस्य रूपं ली मीले मिलयितुं न तु चुरादिगणे क्षम्यतां मीलयितुं मीलितुं कुत्र अस्ति द्रष्टव्यम् मील् धातु न तु चुरादिगे क्षम्यतां चुरादिगे न वर्तते चिन्तयामि भवादिगणे एव वर्तते तेन मी उन्मीलनं नेत्र उन्मीलनं क्लोसिंग द आईज मिलित उन्मीलनं okay then many dhatus are there akaradi dhatavah It should be Melitum or Militum? मीलितुं right मेलितं कथं भवति उपदा दीर्घः न तु ह्रस्वः the 202 mil dhatu ओ not तत्र mil ओके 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 तत्र मेलितुं यस् यस् तत्र मेलितुम् एव यस् दट्स् करेक्ट यस् देन् मुच् धातु muktu दिवादिगणधातुः सारी तुदादिगणधातुः मुञ्चति मुच् प्लस् तुमुन् अनिट् मोच् muktum मोक्तुत्वं मोक्तुं यस् मुद् मोद प्रमोद राइट मुद् मोदितुं moditum मुद् मोद् मोदितुं देन् चिन्तयामि धातुः अस्ति मोक् धातुः पश्यतु अत्र धातुः औपदेशिक रूपं मूर्छा इत्युक्ते किम् अनुनासिक अच् इत् भवति तेन रूपं किम् मूर्च् राइट मूर्च् कथं मूर्च् भवति न भवति यथा पश्यतु मूर्च् मूर्च् इति अनुबन्ध अपनयने धातोः रूपं मूर्च् अनुबन्ध अपनयने धातोः रूपं तत्र किम् अस्ति पश्यतु तत्र तत्र रेपः अस्ति चकारः अस्ति रेपात् हलिपरे धातोः उपधाभूत रेपायाः हलिपरे उपधाभूत रेपस्य यः पूर्वः यः इक् वर्णः अस्ति तस्य दीर्घादेशः भवति अस्माभिः दृष्टम् एतदपि एतदपि दृष्टमिति चिन्तयामि नो चेत् वदामि कथं भवति इति रेपान्त वकारान्त चिन्तयामि दृष्टम् ओके
अत्र पश्यतु दिव् धातोः रूपं किम्? चुरादि दिवादिगण धातोः लट् रूपं दिव् प्लस दीप्यते दीप दीव्यति। कथं दीव्यति भवति? दिव् धातोः लट् रूपं दिव् प्लस तिप् दिव् प्लस वदतु दिव् प्लस वाट्? शन शन प्लस तिप्। दिव् धातुः वकारान्त धातुः दिव् प्लस यति वकारान्त धातुः यदि रेपान्त धातुः अथवा वकारान्त धातुः पदस्य अन्ते भवति अथवा हलि परे हल् वर्णे परे तत्र उपदा वर्णस्य उपदा इकः इक् वर्णः इकः स्थाने दीर्घादेशः भवति। तेन दिव् इकारस्य दीर्घादेशं कृत्वा दीव्यति इति रूपं किल? यस् या Yes. दीर्घः भवति। तद्वदेव एतदपि दृष्टं कृ धातुः अस्ति कुत्र? तुदादिगणे तुदादिगण धातवः दिवादिगण धातः इत्येतेषां धातूनां चर्चा विस्तारेण अस्माभिः पूर्वं कृता। We have seen first conjugation, fourth conjugation, sixth conjugation long back. दिव् धातुः दिवादिगण दिव् धातुः तदेव प्रथम धातुः दिवादिगण दिवादिगण दिव् धातोः लट् रूपं तद्वत् तुदादिगण इदानीं तुदादिगण कृ धातोः लट् रूपं पश्यतु कृ प्लस टिप् सार्वधातुक प्रत्यये परे when सार्वधातुक प्रत्यय तिप् प्रत्यय follows धातोः परः वदतु गणविकरणं Ganavakran. कः? तुदादिगण विकरण प्रत्ययः कः? श श भुवादिगणस्य शप् तुदादिगणस्य शन तुदादिगणस्य श तत्पूर्वम् एतत् कर्तव्यं कृ धातुः गतवर्गे अस्माभिः दृष्टं किं तत् ऋकारान्त धातोः तत् पूर्वं कृत्वा एव एतत् कर्तव्यं। पूर्वं किं करणीयं धातुः कृ धातुः किमपि निमित्तं नास्ति ऋकारान्त धातोः इर् आदेशः ऋकारस्य स्थाने इ यदा ऋकारस्य स्थाने अनादेशः भवति तत्र रेपः अपि परः भवति किल तेन किर् इति रूपम् अतः किर् प्लस अतः किर् प्लस श प्लस ति अत्र श इति किम् आ एव किर् प्लस अ प्लस ति तेन रूपं भवति किरति किल किरति एतदपि रेपान्त धातुः एव किन्तु परः न तु व्यञ्जनम् अस्ति अच् अस्ति अतः पूर्व रेपात् पूर्व इकः स्थाने दीर्घादेशः अत्र न भवति किन्तु अत्र पश्यतु यदा किर् प्लस थ प्रत्ययं योजयित्वा तत्र किं भवति किर् प्लस थ किर् प्लस त वदतु अत्र दीर्घ भवति अत्र किं भवति अत्र तकारस्य रेपान्त धातुः
परः हल् वर्णः अस्ति, रेपात् पूर्वः इकः अस्ति, इकः, अतः इकः स्थाने दीर्घादेशः भवति किल। किन्तु तत्पूर्वम् एतत् कर्तव्यम्, निष्ठातकारस्य रेपात् उत्तरस्य निष्ठातकारस्य नकारः भवति। यद्यपि नकारः भवति अत्र, तदपि अल् वर्णः एव किल, नकारः अल् वर्णः। अनन्तरं रेपात् उत्तरस्य दीर्घादेशः कृत्वा रेपात् उत्तरम् अत्र दन्त्यनकारः, तस्य मूर्धन्यादेशः, तेन कीर्ण इति रूपम्। कीर्ण विकीर्ण किल, अवगम्यते। एतेन ज्ञातुं शक्यते वकारान्त रेपान्त, वकारान्त धातुः वा रेपान्त धातुः वा पदान्ते वा हल् वर्णे परे भवतु, पूर्ववर्णस्य एकः स्थाने दीर्घादेशः किल। किन्तु अत्र धातुः अस्ति, मूर्च् धातुः इति धातुः अस्ति। तत्र मुर् अनन्तरं चकारः अस्ति किल। मुर् इति न तु धातुः, मुर् न धातुः, न मूर्च् एव धातुः किल। यद्यपि अत्र धातोः पश्यतु, धातोः उपदा भूत रेपस्य पूर्ववर्णः यदि इक् वर्णः, परवर्णः हल् भवति, तत्रापि उकारस्य स्थाने इकः स्थाने दीर्घादेशः भवति। तेन धातोः रूपमेव मूर्च् इति भवति। मूर्च् इति भवति रूपम्, अवगम्यते। मूर्च् इति रूपम्। Yes, understand? Yes. Yes. मूर्च् इति रूपं भवति। ओके। अतः अत्र मूर्च् इति कृत्वा धातोः रूपं मूर्च् इति कृत्वा तस्य तुमनन्तरूपं किम्? मूर्छितुम्। अत्र अन्यविषयः अपि अस्ति, तदपि वदामि, पश्यतु। मूर्च् इति अस्ति, अथवा अन्यरूपमपि अस्ति। अत्र एतत् पश्यतु, धातुः मूर्च् अस्ति किल। तत्र अस्मिन् धातौ अच् वर्णः कः? ऊकारः, राइट। ऊकारः अच् वर्णः। अचः परः कः अस्ति? अचः परः रेपः अस्ति किल। अचः परः रेपः। रेपात् परः किमस्ति? रेपात् परः अचः परः रेपः अस्ति। रेपात् परः किमस्ति? चकारः। चकारः अस्ति किल। मूर्च् इति एकं रूपम् अस्ति। भवतु, मूर्च् इति एकं रूपम् अस्ति, विकल्पेन अन्यरूपमपि अस्ति। कथं भवति? अत्र पश्यतु, उकारः अच् वर्णः, अकारात् अच् वर्णात् परः रेपः अस्ति। रेपात् परः किमस्ति? चकारः अस्ति किल। चकारः यर् प्रत्याहार
अंतर प्रत्याहारे अंतर अन्तः अस्ति किल यर् प्रत्याहार आरे अस्ति यर् प्रत्याहारान्तर्गतः किल चकारः यर् इत्युक्ते किं यर् वर्णाः यर् सर्वे व्यञ्जनानि व्यञ्जनानि एक्सेप्ट हकारं वर्जयित्वा ऊष्म मृदु प्राणं वर्जयित्वा महाप्राणव्यञ्जनं वर्जयित्वा सर्वे व्यञ्जनानि यर् प्रत्याहारे अन्तर्गताः सन्ति किल yes or no what is यर I have read up to शशसर् अत्र एकं सूत्रमस्ति यदा अचः पूर्वः रेपः तत्परः यर् वर्णः अस्ति तत्र यर् वर्णः यः यर् वर्णः अस्ति तस्य किं भवति तस्य द्वित्वं भवति इति एकं विशेषनियमः अचोरहाभ्यां द्वे इति सूत्रम् अस्ति we have not seen don't worry just try to understand that is repa or hakara akara not here that's why I'm not saying that repa which is preceded by ach followed by yar that yar will get duplicated okay this vikalpa optional अनन्तरं किं भवति चकारः अनन्तरं चकारः जल जलि जल वर्णः अस्ति परः खर् वर्णः जलां करि चर्तादेशं कृत्वा रूपं मूर्च् इति रूपम् अन्यरूपमपि अस्ति मूर्च् एतदपि दृश्यते भाषायां मूर्च् डोंट थिंक दिस इज समथिंग एल्स the same thing alone tatra I write here achaha parah rahoh ityukte repah athava akarah achaha parah rahoh repah अथवा अकारः अस्ति रहाभ्यां परः यः यर् अस्ति तस्य यः यर् अस्ति तस्य किं भवति द्वित्वं भवति this is a sutra please note अचः परः रहौ यदि अचः परौ रेपः वा अकारः अस्ति रहाभ्यां परः यकारः अस्ति तर्हि यदि अचः परः रेपः वकारः अस्ति रहाभ्यां परः यर् अस्ति तर्हि तस्य इत्युक्ते यरः द्वित्वं भवति gets duplicated तेन मूर्छ is to swoon to faint मूर्छा मूर्छितः right अतः रूपं मूर्छितुम् अस्ति अथवा मूर्छितुम् अपि अन्य रूपमपि अस्ति understand अन्य उदाहरणं वदामि अचोरकाभ्यां द्वे एतत् अचोरकाभ्यां द्वे इति सूत्रेण भवति अचोरकाभ्यां द्वे इति सूत्रम् 8446 चिन्तयामि 8446 another example पश्यतु एतदेव सूत्रम्
अचौरगाभ्याम् अस्य अन्य उदाहरणं पश्यतु। यथा वयं जानीमः ब्रह्म अस्ति किल, ब्रह्म और ब्रह्म। अत्रापि किम् अस्ति, बकारः ब्र प्लस हकारः अनन्तरं मकारः प्लस आ। हकारः अस्ति, अकार कुत्र अस्ति, अकारात् परः। ब्र इत्युक्ते तत्र बकारः रेपः अनन्तरम् अकार, अकारात् परः हकारः अस्ति, तस्मात् परः किम् अस्ति, यर्वर्णः मकारः अस्ति। तस्य द्वित्वं कृत्वा किं रूपं भवति, ब्रह्मा अपि, एतदपि रूपमेव ब्रह्म, अन्यरूपमपि अस्ति ब्रह्म इति अवगम्यते। ब्रह्म इति कुत्रापि कस्मिंश्चित् पुस्तके ब्रह्म इति एतत् रूपमपि दृश्यते एव, ब्रह्म इति द्वित्वं भवतु। इदानीं मुष् धातुः दृष्टवन्तः, अनन्तरं मुष् धातुः, मुष् स्टेये टु स्टील्, मुष् धातुः मोषितुम् इत्युक्ते कस्मिन् गणे वर्तते रूपं, मोषितुम् इत्युक्ते किं, कुत्र, वादिगणे एव किल, वादिगणे एव शप् प्रत्यय विकरणप्रत्ययः भवति, तेन एव अङ्गकार्यं भवति उपदा यः गुणादेशः। मुग् धातोः रूपं मुग्, मुग् धातुः कुत्र वर्तते, कस्मिन् गणे वर्तते, अस्माभिः एतदपि दृष्टं। मुग् धातुः डत्वं गत्वम् इति तत्र दृश्यते एव। मुग् धातुः द्विवादिगण धातुः, मुह्यति, मुग्यतः, मुग्यन्ति किल। मुग् धातोः रूपं वेट् धातुः, मुग् प्लस् तुम्, मोहितुम् इति एकं रूपम्, अनिट् इति मोहितुम् इट् इति कृत्वा मोहितुम् इट् इति कृत्वा अनिट् चेत् मुग् प्लस् तुम्, मु मो अनन्तरं हकारस्य अकारात् परः जल् वर्णः मोड्, डकारादेशः, डकारादेशात् तत् अनन्तरं धत्वम् अपि भवति धुम्, अत्र अनन्तरं ष्टुत्वं ढुम्, डकार डकारे परे डकारस्य लोपः, तेन मोडुम् इति रूपम्। अन्यरूपमपि अस्ति, मुग् प्लस् तुम्, वा दृह मुह श्नुः श्निहाम्, मुग् धातोः विकल्पेन हकारस्य स्थाने गकारादेशः अपि कृत्वा अत्रापि धत्वं कृत्वा मो, अनन्तरं जष्टुम्, तेन मोग्धुम् इति अपि रूपम्, अन्यरूपमपि अस्ति। तत् मोहितुम् अथवा मोढुम् अथवा मोग्धुम् इति रूपत्रयम्। मृ धातुः, मृ कस्मिन् गणे वर्तते, मृ धातुः तुदादिगणे, म्रियते, म्रियेते, म्रियन्ते इति रूपम्। अनिट् धातुः एव, मृ प्लस् तुमन्, मृ मर् मर्तुम् इति रूपम्। मृग तुरादिगण, टु सर्च्, मृगयितुम्, मृगयितुम् चुरादिगण धातुः, मृग प्लस निच्, मर्गी, मर्गे, मर्गय, मर्गयितुम्, मर्गयितुम्, सारी, यस, नॉट मृगयितुम्, मर्गयि मृगयितुम्, ओके, नॉट मर्गयितुम्, मृगयितुम्, या अत्र किञ्चित् विशेषण नियमः अस्ति, मृगयितुम् एव, न तु मर्गयितुम्। चुरादिगण धातुः तत्र किं भवति, मर्गयितुं कथं भवति, न तु विशेषणं। मृग् धातु, मृग् प्लस् निच्, मृग् प्लस् निच्, तत्र किं भवति,
तत्र अत्र निच् नित् प्रत्ययं योजयित्वा उपधावर्णः ऋकारः अस्ति, तस्य गुणादेशः भवति, किन्तु न भवति। केन न भवति? Only अत्र at सारी upada at will get the verb. अत्र धातुः न तु मृग मृग इति धातुः, अदन्त धातवः मृग धातु। निच् प्रत्ययं योजयित्वा तत्र मृग प्लस अकारस्य लोपः भवति। यथा अस्माभिः पूर्वं दृष्टं कथ धातोः रूपं कथ घन तद्वत् एव। कथ घन कथयितुं गणयितुं तद्वत् अत्रापि अकारान्त अदन्त धातुः। केचित् अदन्त धातवः सन्ति चुरादिगणे, कथ घन मृग इति। निच् प्रत्यय आदधातुक प्रत्यये परे अकारस्य यः अकारः वर्तते अन्ते तस्य लोपः भवति। लोपं कृत्वा अतः अत्र ऋकारः उपधा वर्णः निच् प्रत्ययस्य कृते, अतः अङ्गकार्यं भवति। किन्तु यदा अङ्गकार्यं भवति तत्र यः अकारः लोपः अभवत् तत् स्थानिवत् भवति। यथा यदा अकारः भवति तदा अङ्गकार्यं न भवति किल, तद्वत् भवति इति कृत्वा मृगयितुम् एव इति रूपं, न तु मृगयितुम्। अंडर्स्टैंड? स्थानिवत् भावः विशेषनियमः अस्ति। We have seen, I think I taught you, right? Katha Kathayitum, same thing here also. Do you remember that? Ajaj. Mrigayitum, Ganayitum, same thing. When Nish Pratyaya follows, Achaf Parasmin Purva Vido, there is a sutram for that. When, due to a Paranimitta, a Lopadesha happens, an Adesha happens in the place of a vowel, and because of the same nimitta, if a karya can happen before that, then that adesha what has come, that stani in the place of stani, that lopadesha has come, it will be like stanivat, as though some entity will be there present that will block further angakaryam happening. That's what we saw in kathayitum, ganayitum. Same thing here also, mrigayitum only. तदेव विशेष नियमः। तद् वयं जानीमः, पूर्वं दृष्टमेव। Understand? Please. Remember, you know, fine. Otherwise, 10th conjugation we will see. This is an important rule. 10th adanta dhatu. For all adanta dhatu, this niyama is there. Kata iti dhatuhu adadhatuka adanta akaranta angasya akaranta dhat akarantasya angasya अकारस्य लोपः भवति सार्वधातुक आदधातुक प्रत्यये परे लोपं कृत्वा कत् उपधावर्णः इदानीम् अकारः नित् प्रत्यये परे उपधायाः दीर्घत्वं भवति वृद्धि आदेशः भवति अत्र भवति वा यदा भवति तदा यः अकारः लोपः अभवत् तद् तत्र अत्र भवति इति कृत्वा अंगकार्यस्य निषेधः भवति अंगकार्य इज नेगेटेड तेन एव कथयति इति रूपं कत् प्लस इदानीं निच् कति कति कते कथयति नो चेत् खातयति इति अनिष्ट रूपं सिद्ध्यति अंडरस्टैंड we don't have खातयति इति रूपं अनिष्ट रूपं that is why we have this special तानिवत् आदेशः what has become lopa, it will be present as it were to prevent any angakaryam happening before that adesha, right? Understand? I hope it's clear. Then mrij dhatuh kutra vartate kasmin gane mrij dhatuh ललाट लिखितालय का परमाष्टुम न शक्यते माष्टुम परमाष्टुम माष्टुम एतदेव रूपं मृज धातु अदादिगण धातुः मृज धातुः मृज मार्जनम पुनर्मार्जनम in संध्यावंदनम comes right same this is a dhatu
Marjanam, Punarmarjanam. So, मृज धातोः रूपं वेट् धातुः अतः किं भवति मृज प्लस इतुं मृज प्लस इतुं इति एकं रूपं मृज प्लस तुमन अन्य रूपं मृज प्लस तुमन मृज प्लस तुम व्रश्च भ्रश्च सृज मृज अस्ति वा yes or no yes therefore तत्र जलादि प्रत्यय परेश अत्र मर् अतु मर् that पश्यामः किं भवति इति मृष अत्र मृ अत्र किं भवति अत्र एकं नियमः अपि नियमः अस्ति चिन्तयामि तदपि दृष्टम् इति पूर्वं कुत्रापि दृष्टं somewhere we have seen where we have seen yes here I think 6447 I think that we have seen there won't be 1 minute let me verify it tatra 6159 kutrapi 6159 yes why it is become like this anudatasya ऋतुपदस्य अनुदातस्य this is ऋतुपदस्य this is a one vikalpyate why it has happened like that okay this is cha maybe anudatasya cha ऋतुपदस्य vikalpyate this I taught if you remember this धातु अनुदात धातु उपदेशे अनुदात स्वर अनुदात धातु अनुदात इत्युक्ते धातोः अकारस्य अचः स्वरः चारण स्वरः अनुदातस्य धातोः ऋकार उपदस्य ऋकारः उपदा वर्णः ऋकार उपदस्य अनुदातस्य धातोः जलादि अकित् प्रत्यये परे आगमः भवति आगमः भवति इति सूत्रमस्ति so agama will come and agama is mitagama mitvat kutra bhavati mitvat it has come here you can see dhatu is tru plus tru plus a becomes tru plus a yansantim kritva tra therefore traptum iti rupam this is vikalpa taraptum iti rupam anya rupam taraptum iti rupam understand you have seen this before you follow what I'm saying yes or no Yes. anuda this we have seen trip dhatu is rikara upada dhatu and dhatu having the swara anudata that you have to refer to the dhatu pata don't worry by that then agama is vikalpyate so
सेट धातु, वेट धातु, therefore tarpitam iti ekam रूपम, tartum iti अन्य रूपम, traptum iti api रूप, कथम traptum iti रूपम रूपम भवति तृ, then r plus a tra ensandim krutva traptum, right? This amagama is vikalpyate. Understand? Yes, sir. Okay. So तद्वत् अत्रापि उपदा वर्णः ऋकारः, उपदा वर्णः ऋकारः अस्ति, उपदाभूत उपदा वर्णः ऋकारः अस्ति, and धातु is धातु उपदा अनुदातस्य उपदा ऋकारस्य धातोः जलादि प्रत्यये परे, this is the जलादि प्रत्यय, therefore विकल्पेन अम् भवति, अम् आगमः भवति, विकल्पेन अम् आगमः भवति, जलादि किति प्रत्यये परे. Okay, that part we'll see. Now here मृज धातुः, मृज प्लस इतुम् इति अकित् प्रत्यय, अतः अंगकार्यं भवति. अंगकार्यं किं भवति? अत्र विशेष नियमः अस्ति मृज धातोः. Important. What is that? We have seen means mrij dhatu, which is in which conjugation? It is in the second conjugation. Okay, second conjugation we have not seen. Mrij dhatu when followed by water pratyaya. Sarvadhatukam bhavatu adadhatukam mrijer vriddhihi sutram is there. Mrij dhatoho vriddhi adeshah bhavati. Tena mru will become vriddhi. Vikarasya vriddhi varnaha mar. Therefore marj plus tum, marjitum. Please note, mrij dhatu is an exception, not gunadeshaha. We have like that, mrij dhatu is one exception. Similarly, mider gunaha iti, one more dhatu is that. Mid dhatu belongs to it is fourth conjugation. Mid dhatu, divadi. Chintayami divadi iti. Divadi dhatu. That also what will happen? Fourth conjugation is shan in latlakara. But still, angakarya will happen. Become made. Therefore, we have the form medyati. Katam medyati iti rupam bhavati. Should be midati. No. Because mider gunaha iti sutrena medyati iti rupam. So midadhatu and mrij you can remember. And followed by sarvadhatu kadadhatuka yoho vriddhihi bhavati. Tena marjitam iti rupam bhavatu. Then here what happens? Mru plus jaladi pratyaya and akit pratyaya. Therefore, is optional. Agama is optional. Therefore, atra is amagama is optional. Okay. So then, therefore, we have how many forms? One more form also is there. Okay, that also I will write. Without and with Without I will write one form, and with also I will write another form. So maritum. So then brij plus tumun. Brije vriddhihi. Iti sutrena or marj. Then jakara is there. Jakara followed by brascha mrja. By that this becomes shakara. Then becomes two. Therefore we have marshtum. This is without agama, one form. Then with agama also another form is there, which is mrich plus tum. Tatra agamam krutva bhavati. Upada is not rikara. Ataha
Angakaryam na bhavati, Angakar na bhavati, Bru plus A is Sandhikaryameva, Mra, Jakarasya, Shakara, Anantaram Shtutvam, Tena, Brashtum. Understand? So, Mirjair Viddihi, one form, and that we have to write that Anudatasya, Rit, Ritupadaya, Ritupadasya, Anyatarasya, just write simple words I'm writing, I'm not writing the sutra, va bhavati. Tena mrashtumiti rupam, marshtumiti anya rupam. Okay. Oh, this makaranta dhatu is going on. I think another 5 dhatus are there. I will do it. Then maybe twa we can see next class. Then mrd dhatu. Mrd becomes marditum. Dvadi conjugation. Then mrish dhatu. Okay, this dhatu also same means As same well. anudatasya rutupadadasya tena rupadvayam kim tat. One form is mru will become mar and shakaranta dhatu followed by jal becomes shatvam and shrutvam tena marshtumiti ekam rupam amagavam kitva mra mrish mrashtum. Can you form? Understand? Mrashtumiti ekam rupam marshtum same with amagama. So we'll write this is shakara vikalpena bhavati jaladi akit pratyaya pare. Same thing. Okay. Then mrish dhatu becomes marshitum, said dhatu. Then na dhatu, na iti dhatuhu vartate. Na will become, when followed by shit pratyaya, first conjugation. Na will become man, therefore manati, manataha, mananti iti rupam. The dhatu lat rupam. Anyway, bhavatu. Then na plus tum, natum, simple. Anik dhatu. Mlai dhatu, last dhatu, makaradi. Mlai plus tuman. What is the form? You know it. Yajanta dhatu, followed by ashit pratyaya, ashiti pare, pratyaya pare, echaha, stane, adeshaha. Life is Tena, mlatum, iti rupam. Right? Mlatum. Just go through all this once. Tva pratyaya, we don't have time. Maybe we can do it in the next class. Next class, ekara dhatu, that will be few only. Then we can see tva pratyaya. You have to be ready for some difficult things. We'll see next class. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. Thanks to Girija ji also. Class was started 7 years before, 8 years before, Yeah. 2019. so happy Yes. birthday to all of us. Yes. Yes. It means still we have Dhanyawada, not Guruji. seen many things. A lot of things yet to be seen. Kattaradu kaimannalavu. What we have learned is only a handful. Okay. That's why I don't start like doing like batches. It goes on and on and on. And of course, all will not stay. That doesn't matter. Half of this crash course, that Samskrita Bharati, that is fine. That people want to. But ours is full learning. I also learn many things I recall. It's helpful for me. That's why I do like this. My motive is not to do any this course by course, so many batches. No, that is not my goal at all. I never do it. 1, 2 batches only I'm doing. One is advanced, and this also becoming advanced now. We'll go on as long as we are together. Let's see. Dhanyavadaha.
ಧನ್ಯವಾದ ಧನ್ಯವಾದ ಗುರುಜಿ. As long as we are ಧನ್ಯವಾದ interested ಗುರುಜಿ. and stay ill and healthy, till then it will go. Ishvara Icha. Yeah. Thank you. Dhanyavadaha. ಧನ್ಯವಾದ ಗುರುಜಿ. ಧನ್ಯವಾದ.